अमृतहस्ताय विद्महे महाशक्तिनेत्राय धीमहि तन्नो अप्पादि प्रचोदयात्। ॐ सुवर्णवृष्टिं कुरु मे गृहेशी, सुधान्यवृद्धिं कुरु मे गृहेशी, कल्याणवृद्धिं कुरु मे गृहेशी। ಮಗು ಯಾರ್ದಿದು? ಮಗು ಯಾರು? ನೀನು ಅಲ್ಲಿ ಕೂತ್ಕೋ, ಅಲ್ಲಿ ಯಾರನ್ನ ಬಿಡಬೇಡ, ಕೂತ್ಕೋ ಅಲ್ಲಿ. सुवर्णवृष्टिं कुरु मे गृहेशी, सुधान्यवृद्धिं कुरु मे गृहेशी, कल्याणवृद्धिं कुरु मे गृहेशी, विभूतिवृद्धिं कुरु मे गृहेशी। अम्मा, सुवर्णवृष्टिं कुरु मे गृहेशी, सुधान्यवृद्धिं कुरु मे गृहेशी, कल्याणवृद्धिं कुरु मे गृहेशी, विभूतिवृद्धिं कुरु मे गृहेशी। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, समस्तसन्मङ्गलानि भवन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। सर्वं श्री जगदम्बार्पणमस्तु। सर्वं श्री गुरुचरणार्पणमस्तु।